गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। एवं धावत् प्राकृतप्रक्षयान्ते भ्रामे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिदास्तरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरदोऽस्य रात्रिम्। अस्मात्तृषां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः। पञ्चाशतप्तमधुना स्ववयोत्तरूपम् एकं परात्तमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पञ्चात्तिनावतरणे च भवद्विलासान्। दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वमिसन्निलील्ये जगन्ति च त्वज्जरडं जठरं समीयुः तदेदमेकार्णवमासि विश्वम्। तवैव वेषे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादि सदा किलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिलजीवताम्ना। चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधयत्वां किल विश्वनाथ। विभुत्य सत्त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् देष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु तदाददृष्टिम्। ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला सङ्क्षेपरूपं मुकुलायमानम्। तदेतदम्भोरुहकुड्मलं ते कळेबराद्धोयपदे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलं न्यकृन्दत्। सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवासविष्णो। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः।